अथ नवमोऽध्यायः। मेषराशेः भरणी नक्षत्रस्य द्वितीयचरणम्। शिव उवाच अथ द्वितीये वक्ष्यामि भरण्याश्चरणं प्रिये। तस्य सर्वं प्रवक्ष्यामि यत्कृतं पूर्वजन्मनि। अयोध्या पुरतो देवी क्रोशमात्रे प्रदक्षिणे। जानकी नगरे शुभ्रे द्विजश्चासीत् स तस्करः। ब्रह्मकर्म परिभ्रष्टो मद्यपानरतस्तदा। स वेश्यानिरतो नित्यं पत्नी तस्य पतिव्रता। पतिभक्तिरता नित्यं देवपूजासु तत्परा। एकदा ब्राह्मणोऽप्येवः क्षुधार्तो दुर्बलः प्रिये। अन्नं च याचयामास लम्पटं प्रतिवत्सले। दुर्वचश्चावदद्देवी भिक्षुकं प्रति दुर्बलम्। आत्मघातः कृतस्तेन दुर्बलब्राह्मणेन च। ततो बहुतिथे काले मरणं तस्य चाभवत्। पातिव्रत्येन तत्पत्न्याः सत्यलोकं जगामसः। बहुवर्षसहस्राणि स्वर्गे वासोऽभवत् प्रिये। ततः पुण्यक्षये जाते मर्त्यलोके समानुषः। पूर्वपापफलात् देवी पुत्रकन्या विवर्जितः। तदुद्देशेन मरणं ब्राह्मणस्याभवत् पुरा। मद्यपानं कृतं तेन ततः कुष्ठी प्रजायते। तस्य शान्तिं प्रवक्ष्यामि यतः पापात् प्रमुच्यते। गायत्री मूलमन्त्रेण लक्षं जाप्यं प्रयत्नतः। दशांशं होमः कर्तव्यो विप्राणां भोजनं 100। विधिवत् पूजयेत् देवी कपिलां स्वर्णभूषितां। दद्याद् विप्रायतां देवी विदुषे ज्ञानरूपिणे। ततः पुत्रः प्रजायेत रोगनाशो भवेदनु। इति नवमोऽध्यायः।